जगदानन्दकारणीं कुम्भाभिषेक प्रवर्तोऽहम् अनुज्ञां दिगिमे श्री सम्राज्ञा ओं जातवेदसो सुनवामसो ममरातिं इतो निदहाति वेदाः सनत्वरिगवि दुर्गानि विश्वा नावेव सिन्धं दुरिराजग्निः ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोधनीं कर्ममले दुदुष्टां दुर्गां देवीगं शरणमगं प्रपद्ये सुधरसिधरसे नमः अग्ने त्वं मारयानव्यो अस्मान् स्वस्तिप्रति दुर्गानि विश्वान् पूष्य पृथ्वी बहुलान् उर्वे भवान् दोषाय तनयाय संयोः विश्वानिनो दुर्गाः जातवेदस्मिन् दुर्मणावान् दुरिदादिपरिहिम् अग्ने त्रिवन्मनसा गृहाणोऽस्माकं बोध्यविधा तनूनान् प्रवणादितकं सगमानम्